येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अ इ उन ऋ ए ओंग ऐ औच हय वरट लन यमगणनं जभै घड़दश जबगड़दश ख फ च ठ त च ट त कपैष ससर हल इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः। चतुर्थोऽध्यायः। प्रथमः पादः। 161 मनोर्जाता वैयतौ शुक्च मनोर्जाता मय्यतौ शुक्च मनोर्जाता मय्यतौ शुक्च अपत्यं पौत्र प्रभृति गोत्रम् अपत्यं पौत्र प्रभृति गोत्रम् अपत्यं पौत्र प्रभृति गोत्रम् जीवति तु वंश्ये युवा जीवति तु वंश्ये युवा जीवति तु वंश्ये युवा भ्रातरि च ज्यायसि भ्रातरि च ज्यायसि भ्रातरि च ज्यायसि वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वृद्धस्य च पूजायाम् वृद्धस्य च पूजायाम् वृद्धस्य च पूजायाम् यूनश्च कुत्सायाम् यूनश्च कुत्सायाम् यूनश्च कुत्सायाम् जनपदशब्दात् क्षत्रियादै जनपदशब्दात् क्षत्रियादै जनपदशब्दात् क्षत्रियादै साल्वेय गान्धारिभ्याम् च साल्वेय गान्धारिभ्याम् च साल्वेय गान्धारिभ्याम् च द्वैमगधः कलिङ्गसूरमसादन् द्वैमगध कलिङ्गसूरमसादन् द्वैमगध कलिङ्गसूरमसादन् वृद्धेत् वृद्धेत् कोसलाजादा वृद्धेत् कोसलाजादात् न्ययङ् वृद्धेत् कोसलाजादान्यं वृद्धेत् कोसलाजादान्यं कुरुनादिभ्योऽन्यः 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 साल्वावयव प्रत्यग्रथकालकूटाश्वकादि साल्वावयव प्रत्यग्रथ कलकूटाश्मकादिं साल्वावयव प्रत्यग्रथ कलकूटाश्मकादिं ते तद्राजाः ते तद्राजाः कम्बोजाल्लुक् कंबोजाल्लुक एक निमिषं स्त्रियामवन्ति कुन्ति कुरुभ्यश्च स्त्रियामवन्ति कुन्ति कुरुभ्यश्च स्त्रियामवन्ति कुन्ति कुरुभ्यश्च अतश्च न प्राच्य भर्गादियौधेयादिभ्यः न प्राच्य भर्गादियौधेयादिभ्यः न प्राच्य भर्गादियौधेयादिभ्यः ज्ञाद्विगोषिद्गौरादि
वाहो दैवयज्ञिययोर्द्व्यचोर्महाकुलान् मनोर्जातौ अष्टादश ज्ञाब्द्विगोः शिद्गौरादिवाहो दैवयज्ञिययोर्व्यचो महाकुलान् मनोर्जातौ अष्टादश ज्ञाब्द्विगोः दैवयज्ञिययोर्व्यचो महाकुलान् मनोर्जातौ अष्टादश इति पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः। इति पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः। इति पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः। उत्तमम्। धन्यवादः। इदानीं के वक्तुमिच्छन्ति कृपया हस्तं प्रसारयन्तु। तृतीयाध्यायादारभ्य यत्किमपि पादं वा वक्तुं शक्यते। चेत् अहमेव कांश्चन जनान् अहमेव पृच्छामि। सत्यवागीश्वर हरि ओम्, श्रूयते वा महोदय? श्रूयते महोदय। अहं तृतीयाध्यायस्य प्रथमः पादादारभ्य वक्तुमिच्छामि। प्रथमतः उच्यताम्। प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्तितौ गुप्तिज्किद्भ्यः सन् मान् बधदांशान्भ्यो दीर्घश्चाभ्यासस्य धातोः समानकर्तृकात् धातोः समानकर्तृकादिच्छायां वा धातोः समानकर्तृकादिच्छायां वा धातोः कर्मणः एकनिमिषं धातोः कर्मणः समानकर्तृकादिच्छायां वा क्षम्यतां धातोः समानकर्तृकाद् धातोः कर्मणः समानकर्तृकादिच्छायां वा सुप आत्मनः क्यच् काम्यच्च उपमानादाचारे कर्तुः क्यं सलोपश्च भृशादिभ्यो भुव्यच्वेर् लोपश्च हलः लोहितादिदाज्भ्यः क्यश् कष्टायक्रमणे कर्मणो रोमन्थतपोभ्यां वर्तिचरोः बाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रङः क्यच् पुच्छभाण्डचीवराण्णिङ् मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततूस्तेभ्यो णिच् धातोरेकाचो हलादेः क्रियासमभिहारेयङ् नित्यं कौटिल्ये गतौ लुपसदचरजपजभदह दशगृभ्यो भावगर्हायां सत्यापपाशरूपवीणातूलश्लोकसेनालोमत्वच वर्मवर्णचूर्णचूरादिभ्यो णिच् हेतुमति च कण्ड्वादिभ्यो यक् गुपूधूपविच्छिपणिपणिभ्य आयः ऋतेरीयङ् कमेर्णिङ् आयादय आर्धधातुके वा तनाद्यन्ताधातवः यतासीलृलुटोः तिब्बहुलं लेटि कास्प्रत्ययादाममन्त्रे लिटि इजादेश्च गुरुमतोऽनृच्छः दयायासश्च उषविदजागृभ्योऽन्यतरस्यां भीः ह्रीभृहुवां श्लुवच्च कृञ्चानुप्रयुज्यते लिटि विदां कुर्वन्त्वित्यन्यतरस्यां। धन्यवादः महोदय। उत्तमरीत्या उक्तम्।
भवान् कण्ठस्थीकरणं कृत्वा उक्तवान् वा दृष्ट्वा उक्तवान् वा? एवं महोदय, कण्ठस्थीकरणं कृतम्। अस्तु, महान् सन्तोषः जातः, महान् सन्तोषः। धन्यवादाः। सत्यवागीश्वर महोदयेन बहु समीचीनतया उक्तं। इदानीम् अग्रे गच्छामः। मीनाक्षी वैकलत्तूर्। नमस्कारः। I will continue from part 1. I will continue. Okay. प्रथमपाद विदां कुर्वत्यन्यसरस्याम् अभ्युत्सादयां प्रजनयां चिकयां रमयामक पावयां क्रियाद्विदामक्रन्निति छन्दसि श्लीलुङि श्लेहेसिच शलयिगुपदादिनिटः श्लिशालिङ्गने न दृशः। स्क्रीन् प्लीस्। निःश्रीदृश्रुभ्यः कर्तरि चङ् विभाषाधेष्व्योः गुपेश्छन्दसि नो नयति ध्वनयत्येलयत्यर्दयतिभ्यः अस्यति वक्तिक्यातिभ्यो अङ् लिपिसि चिह्वश्च आत्मनेपदेष्वन्यतरस्यां पुषादिद्युदादिहृदितः परस्मैपदेषु उषादिद्युतादिहृदितः परस्मैपदेषु सर्तिशास्त्यर्तिभ्यश्च इरितो वा दृस्तम्बुमृचुं लुचुग्लुचुग्लुचुग्लुञ्चुष्विभ्यश्च कृमृद्रुहिरुहिभ्यश्छन्दसि चिन्ते पदः दीपजनबुधपूरितायिप्यायिभ्यो अन्यतरस्याम् कर्मकर्तरि दुहश्च न रुधः तपोनुतापे च। स्क्रीन् प्लीस्। तापे च चिन्भावकर्मणोः सार्वधातुके यक् कर्तरि शप् दिवादिभ्यश्चन् वा भ्राशभ्लाशभ्रमुक्रमुक्रमुत्रसित्रुटिलषः यशोनुपसर्गात् संयसश्च स्वादिभ्यश्नुः श्रुवश्रुच अक्षोऽन्यतरस्यां तनूकरणे तक्षः दुदादिभ्यश्चः रुदादिभ्यस्नं तनादिकृभ्यौः तनादिक्रीभ्यौः दिन्विकृण्व्योरच क्रयादिभ्यस्ना स्तन्बुस्तुन्बुस्कन्बुस्कुन्बुस्कुभ्यश्रु स्तन्बुस्तुन्बुस्कन्बुस्कुन्भ्यश्नुषः स्तन्बुस्तुन्बुस्कुन्भ्यश्नुच हलस्नानझौ हलस्नानझौ. From 81 you can tell next time. Once more you can practice Tanbu and Stanbu Stutra and we can tell next time. Okay. Chandasishaya api. Next time you can tell. Dhanyavada. Okay. Dhanyavada. So next Akhila. Akhila's mother or Akhila? Shweta Akhila. Namaste Mahodaya. I didn't read because my half-yearly exams are going. When will you read? The day after tomorrow I will tell Mahodaya. Okay.
राम राम। शंकर नारायण रामस्वामी எவ்வளவு சூத்திரம் சொல்லிருக்கப்பா இதுவரையும்? நான் இன்னும் 40 சூத்திரம் சொல்றேன். 3.4 1 to 41. 3.4 சொல்லு. என்னாச்சு இவ்வளவு நாள் கிளாஸுக்கு வரல? 2-3 நாளா கிளாஸ்ல இல்ல? அது வேதா கிளாஸ். சொல்லு. अथ तृतीयाध्यायस्य चतुर्थः पादः धातु सम्बन्धे प्रत्ययाः क्रियासमभिहारे लोट् लोटाः सोवाच तत्फलाः समुच्चयेऽन्यतरस्यां यथा विच्छणुप्रयोगः पूर्वस्मिन् प्रमुच्चये सामान्यवचनस्य छन्दसि लुङ् लिटः लिङर्थे लेट उपसम्पादाशङ्कयोश्च तुमर्थे सेन सेक्सेन थीन थीन कद्धि कद्धीन् कद्धि शुद्धीन् तवै तवेन् तवेणः रयैरोहिषि अव्यथिषि दृशे विच्छेच स्वगणमुल्कमुलौ ईश्वरतो सन्कसुनो कृत्यार्थे तवैकेन् केन्यत्तनः अपचक्षेच थाबलक्ष्मणास्थेन् क्रयेवदेचरि होताने जनेभ्यस्तोतो न सुपितृदाः कसनः अलङ्खल्वाः प्रतिषेधयाः प्राचान्त्वा उदीचामागोप्यतिहारे परापरयोगे च समानकर्तकयोः पूर्वकाले आभीक्ष्ण्यणमुल्च यद्यनाकाङ्क्ष विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोश क्रियः खमयि स्वाद्मनमुल् अन्यथैवं कथमित्थन्तु शुद्धा प्रयोगश्चेत् यथा तथा रथो या प्रतिवचन यावतिबिन्दजीवोः चर्मोदयोः कर्मणि दृशिविदः साकल्ये कर्मणि दृशिविदः साकल्ये यावतिबिन्दजीवोः चर्मोदयोः पूरेः वर्षप्रमाण ऊलोपश्चास्यान्यतरस्याम् अचः कर्मकर्तरि निमूलसमूलयोः कषः शुष्कचोर्णरूक्षेषु पुषः समूलकृतजीवेषु हन्क्रेङ्ग्रहः करणे हणः स्नेहने पुषः अस्ते प्रतिग्रहाः स्वे पुषः अधिकरणे बन्धः। धन्यवादः। प्रतिदिनं भवता 40 सूत्राणि यत् वक्तव्यमेव. டெய்லியே ஒரு 20 சூத்திரம் 40 சூத்திரம் சொல்லணும். நீ கையை தூக்கிட்டு பழசா இருந்தாலும் பரவாயில்ல. Even if it is old, it is okay. You have to tell 20-40 sutras. Then only you will revision will happen. Okay. Ram Ram. सुमति सुब्रमण्यन, सुमति भगिनी कथमस्ति भवती? नमस्ते महोदय। किं वक्ष्यसि? अधुना द्वितीयपादे एव अस्मि, तृतीयाध्यायस्य द्वितीयपादे एव अस्मि। तदेव वदतु। आदितः वदामि किं महोदय? वदतु। कर्मण्यन कर्मण्यन वावामश्च आतोनुपसर्गेकः सुपिस्थः तुन्दशोकयो परिमृजापनुदोः प्रेदाज्ञः समीख्यः गापोष्टक हरतेरनुद्यमने च वयसि च आङिताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातो संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोऽग्रेषु सर्तेः पूर्वे कर्तरि क्रियो हेतुताच्छील्यानुलोम्येषु दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्य तद्धनुरुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ शक्रतोरिन् हरते धृतिनाथयो पशौ
फले ग्रहिरात्मं भरिश्च छन्दसि वनसनरक्षिमथां ये जेखश नासिकास्तनयोध्वाद्धेतोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रेलिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुतः असूर्यललाटयो दृशितपोः उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदक्ष च द्विषस्परयोस्तापे वाचीयमो व्रते सर्वयो दारिसहोः। धन्यवादः। धन्यवाद महोदय। पद्मश्री भगिनी। नमस्ते महोदय। तृतीयाध्याये चतुर्थः पादः 21 through 40। ओके। समानकर्तृकयोः पूर्वकाले आभीक्ष्णेन मुल्च न यद्यनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोशे कृयः खमोय్ स्वादुमिनमुल् अन्यथैवं कथमित्थं सुसिद्धा प्रयोगश्चेत् यथा तथयोरसूया प्रतिवचने कर्मणि दृशिविदो साकल्ये यावति विन्दजीवोः चर्मोदरयोः पूरेः वर्षप्रमाण ऊलोपश्चास्यान्यतरस्यां चेलेक्नोपेः निमूलसमूलयोः कषः शुष्कचूर्णरूक्षेषु पिशः समूलाकृतजीवेषु हन्क्रैग्रहः करणे हनः स्नेहने पिशः हस्ते वर्तिग्रहोः स्वे पुषः। धन्यवादः। उत्तमं, वेरी गुड। वेंकटेश्वरन गोपाल। नमस्कार सर। चतुर्थ अध्याय and first part. ज्ञा प्रादिपदिकात् स्वजौ समौ चष्टाभ्यां मिस्येभ्यां सौजसमौ चष्टाभ्यां विस्येभ्यां न्यसिभ्यां न्यसोसां यो सुप् स्त्रियाम् अजाद्यतष्टां ऋन्नेभ्योनीप् उगितश्च पादोन्यतरस्यां तावृचि वनोरच पादोन्यतरस्यां तावृचि न षट्सहस्रादिभ्यः मनः अनो बहुव्रीहेः दाबुभाव्या मन्यतरस्याम् अनुपसर्जनात् दिण्डाणं द्वयसज्जग्नं दिड्ढाणै द्वयसज्जग्नं मात्रचयपक्तं परप् यञश्च प्राचांश्वदत्तद्धितः सर्वत्र लोहितादि पदान्तेभ्यः करव्यमाण्डूकाभ्यां च वयसि प्रथमे द्विगोः अपरिमाणविस्ताचित कम्बल्येभ्यो न तद्दितलुकी काण्डार्ताक्षे। धन्यवाद sir. We can tell from tomorrow. 21 you can tell tomorrow. Okay sir. धन्यवाद. We will end the class here now. स्वस्ति प्रजाभ्यः येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. I see that there is a very slow pace in people raising the hands in Tritiya Adhyaya. It will look, Tritiya Adhyaya will look difficult, but if you practice 20 sutras per day, I think we will all achieve reading and memorizing the same. Let us practice 20 sutras reading at home
please spend half an hour apart from the class. Please try to spend half an hour in reading the sutras or listening to the audio. You can listen to the audio. That itself is a very good thing. So people who have not purchased the audio files, please go to Vyoma site, which is digitalsanskritguru.com. See, you can. I would request and hope that all of you must process this audio. This has been rendered in the studio by people who have studied Mahabhashya and Vyakarana. Just come to these products, come to all products. Then come to this Ashtadhyayi. Now if you come to this Ashtadhyayi, it is Indian rupees 350. This one for foreign people, I think there will be some differential pricing will be there. But you see, you can choose an option here: audio CD, downloadable version, Windows. So downloadable version is something which you can download and you can put it into your mobile. You can transfer all those files into your mobile and start listening. Audio CD also, if you this one, it is not locked, you can take the file. You can even order audio CD and copy the files into your system and start using it. Please order this. Everybody in this class should buy this and start listening to these sutras. This I am not putting in the course page because this is already available. This was one of the first products that we did in the year 2012 or 14. We have done this. Already 6 years, lot of people are using this product. Don't go for any other product in the archive or YouTube or anything. This is the most authentic pronunciation available, and please use this product. And even in the Ashtadhyayi website, we have the audio icon. What you are seeing, the audio is from this product only. But there you have to click on each sutra and learn. Here you will get to get this product fully, so that you can continuously it will recite. And also there will be an anucharanam. There are two kinds of files. There will be an anucharanam, which means the teacher teaching and the student repeating. So you can, if you just play. So for people, Mahila who is cooking, you just play Ashtadhyayi the background in your CD player or MP3 player and start doing your cooking activity. You play this and start doing house cleaning. You do whatever you want. You can play this and then do your other activities also. So then what will happen? Unconsciously, these sutras will start coming into it. See, I am only teaching 40 sutras for 5 classes. Ideally, it should be 10 classes and you all repeating every time. Many times, not everybody is able to repeat and you are unable to practice. And that is why I think there is some lacuna in you all raising the hand and chanting the sutras. This is the only solution for that. So this product is there, class is there, product and class together, you will learn a lot. Today, if you go to one small coffee shop, you will spend so much money. So don't think about money, just buy this product and start using it. Everybody should have a personal copy of this product and you have to buy. Please order this today itself. Don't think that Vyoma is trying to make money out of these products. We will never make money out of these products. This is only for pracharam. If you learn, if any of you learn Ashtadhyayi after taking this product, that is the greatest gift you can give to yourself and to Samskrita Mata. So please, I request all of you to buy this product. After 200 classes, I am doing a marketing for this product. I did not even show in the first 200 classes. कृपया एतत् सर्वे क्रीणन्तु, उपयोगं कुर्वन्तु, पुनः श्रवणं. See, Tritiya sutras are slightly tricky. So if you keep on hearing to these sutras again and again through this audio, and this audio, if you put, it will be 15 minutes, 20 minutes. One pada you can listen in 15 minutes. You can have 15 minutes, 20 minutes, you can listen to one pada. And meanwhile, you will be doing your other work also. So it will be some involuntary learning and revision. And old sutras you should not forget. First adhyaya and second adhyaya. You have all given tests and exams. So you should not forget that also. That also you should be revising. So
please take this class. You are all spending so much time in attending this class. Please take this seriously and do this. Not everybody can do this kind of a high quality learning work. Neither there are teachers who can teach this, neither there are learners who like you who can learn this. It is only a handful of few whom we are all trying to learn this. Thank you very much in your support in protecting the Sanatana Dharma and the Shastra. Learning Ashtadhyayi and Amarakosha was prevalent in India in the 6th century AD in every house. Ashtadhyayi, Amarakosha, every house, everybody used to know this. This has been given by Xuan Sang in his inscription. So all of you know about these things which I have told in the first class. Again, I am trying to repeat and trying to kindle the interest back. What will happen, the human swabhava is that we will lose interest. Suddenly we have lost interest, we were not able to attend some class or something, we lose interest. But Ashtadhyayi is such a thing that, okay, you have not come attended second adhyaya, it's okay, you attend now 4th adhyaya. Start practicing from 4th adhyaya and be regular. 3rd adhyaya we can catch up sometime later. So with this principle, please attend and request all of you to practice the sutras. Dhanyavadaha. Ram Ram.